इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् इति। अत्र सर्वेषु नामसु चतुश्शब्दः अनुवर्तमानः अस्ति। चतुश्शब्दः कथम् आगतः इत्युक्ते चतधातोः उरन् प्रत्ययः चतुर् इति भवति। अनन्तरं मूर्तिशब्दः मूर्च्छधातोः कृतिचि प्रत्यये मूर्तिः इति जायते। चतस्रो मूर्तयः यस्य सः चतुर्मूर्तिः इति। तत्र उपासनार्थं भगवतः अनेकाः मूर्तयः कल्पिताः भवन्ति। विराट् पुरुष इति, हिरण्यगर्भः इति, अव्याकृतः परमात्मा इति, तुरीयः निर्गुण परब्रह्म इति। तत्र निर्गुणं यत् स्वरूपं तदेव यद्यपि पारमार्थिकं भवति तदपि उपास्यते। निर्गुणं भावं मुमुक्षवः चिन्तयन्ति, अन्ये च सगुणं भावं चिन्तयन्ति। इत्येवं चतुर्मूर्तिः इति भगवान् स्तूयते। अनन्तरं चतुर्बाहुः चत्वारो बाहवः यस्य सः चतुर्बाहुः भगवतः विग्रहः श्रीमन्नारायणस्य विग्रहः यदा निर्मीयते तदा चतुष्टयात्मकः निर्मीयते। एकैकस्मिन् हस्ते एकैकं पदार्थं दत्वा शङ्खचक्रगदापद्माभिः चतुर्भिः पदार्थैः सहितः बाहवः भगवतः कल्प्यन्ते। तस्मात् भगवान् चतुर्बाहुः इति स्तूयते। चतुर्बाहवे नमः। अनन्तरं चतुर्व्यूहः इति। चत्वारो व्यूहाः यस्य सः चतुर्व्यूहः इति। अत्रापि भगवतः चत्वारो व्यूहाः कल्प्यन्ते। विशिष्य आगमसम्प्रदाये इदं प्रसिद्धं। वासुदेवः सङ्कर्षणः अनिरुद्धः प्रद्युम्नः इत्येवं विधाः व्यूहाः भगवतः प्रसिद्धाः वर्तन्ते। व्यूहधातोः कर्मणि घञ्प्रत्यये व्यूहः इति शब्दो भवति। चतुर्व्यूहः इति। चतुर्व्यूहाय नमः। चतुर्गतिः इति एतदनन्तरं चतस्रः गतयः यस्य सः चतुर्गतिः। गम्यते इति गतिः। गमधातोः कर्मणि कृतिन् प्रत्ययः। तर्हि चतस्रो गतयः इत्युक्ते चतुर्भिर्धर्मैः चतुर्विधैर्धर्मैः प्राप्यं स्थानम् इत्यर्थः। के ते चतुर्विधाः धर्माः इति चेत् चत्वारः आश्रमाः अस्माकं वर्तन्ते इति कृत्वा ब्रह्मचर्याश्रमे ये धर्माः, गृहस्थधर्माः, वानप्रस्थधर्माः, सन्न्यासीधर्माः इत्येवं चतुर्विधैर्धर्मैः सेव्यो भगवान् इति कृत्वा चतुर्भिरपि एभिः ब्रह्मचर्याचारी गृहस्थ वानप्रस्थ सन्यासिभिः गम्यमानं स्वरूपम् इति कृत्वा भगवान् चतुर्गतिः इति स्तूयते। चतुर्गतये नमः। चतुरात्मा इति तदनन्तरं चत्वारः आत्मानः स्वरूपविशेषाः अस्य इति चतुरात्मा अथवा चतुरश्चासौ आत्मा च चतुरात्मा। चतुरशब्दस्य समर्थ इत्यर्थः। समर्थः सर्वोत्कृष्टः समर्थः। तर्हि चतुरश्चासौ आत्मा स्वरूपं यस्य सः चतुरात्मा इति। भगवान् सर्वसामर्थ्ययुक्तः इत्यभिप्रायेण स्तोतुम् इदं पदं प्रयुज्यते। चतुरात्मने नमः। चतुरात्मा चतुर्भावः चत्वारो भावाः यस्य सः चतुर्भावः। पुरुषार्थचतुष्टयस्य भावः भगवतः वर्तते। भगवान् सर्वपुरुषार्थात्मकः इत्यभिप्रायेण चतुर्भावः इति भगवान् स्तूयते। चतुर्भावाय नमः। चतुर्वेदवित् चतुर्नां चत्वारो वेदाः चतुर्वेदाः। चतुरवयवो वेदः चतुर्वेदः इति वा। चतुरवयवो वेदः चतुर्वेदः तं वेत्ति यथावद्वेत्ति इति चतुर्वेदवित्। चतुरो वेदान् वेत्ति इति चतुर्वेदवित्। विदधातोः क्विप् प्रत्ययः। सकलवेदज्ञः
इति कल्पादौ सर्वेषां वेदानाम् उपदेष्टा भगवान् एक एव भवति इति पुराणेषु प्रसिद्धं। प्रलयकाले अन्तर्हिताः ये वेदाः तान् वेदान् पुनः स्मृत्वा उपदिशति भगवान् सर्वज्ञः इति कृत्वा भगवान् सर्ववेदवित् इति स्तूयते। एकपात् इति अन्तिमं नाम पिण्डातोः कप्रत्यये एकः इति शब्दः। एकः पादः समग्रम् इदं जगत् भगवतः एकः पादो भवति इति श्रुतिषु स्मृतिषु च उक्तं। पादोस्य सर्वाभूतानि त्रिपादस्य अमृतं दिवि इत्यस्ति। एकः पादः सर्वाणि भूतानि इति। तर्हि सकलविश्वात्मकः एकः पादः यस्य वर्तते सः एकपात् इति, अथवा एक एव पारमार्थिकः पादः यस्य एकमेव स्वरूपं सः भगवान् एकपात् इति विशेष्यते। एकपदे नमः इति तत्र चतुर्थ्यां प्रयोक्तव्यम्।